नमो नमः। मैं सत्यनारायण मिश्र, संस्कृत आचार्य, सरस्वती शिशु मंदिर, स्टेशन रोड, बाढ़। आज मैं देववाणी संस्कृतम कक्षा तृतीय पंचमः पाठ के साथ उपस्थित हूँ। सर्वप्रथम वाचन कार्यम। शिक्षकः भो रमेश भवान् उत्तिष्ठतु, पुस्तकं स्वीकरोतु, इदानीं पठतु। रमेशः किं पठामि श्रीमन्? कृष्ण भवान् कथां लिखतु। विवेक भवान् कथां शृणोतु। भवन्तः उत्तिष्ठन्तु, भवन्तः कथां पठन्तु, भवन्तः कथां लिखन्तु, भवन्तः कथां शृण्वन्तु। शिक्षकः भो राधे भवती अत्र आगच्छतु, सुधाखण्डं स्वीकरोतु, इदानीं लिखतु। राधा अहं किं लिखामि मान्ये? शिक्षकः गीतं लिखतु। शुभे भवती गीतं पठतु। नलिनी भवती गीतं गायतु। शालिनी भवती गीतं शृणोतु। भवत्यः आगच्छन्तु, भवत्यः गीतं लिखन्तु, भवत्यः गीतं पठन्तु, भवत्यः गीतं गायन्तु, भवत्यः गीतं शृण्वन्तु। इस प्रकार वाचन कार्य संपन्न होता है। अब इस पाठ में कुछ शब्दार्थ हैं, उसके बारे में जानेंगे। शब्दार्थम लिखतु च स्मर्तु। उत्तिष्ठतु अर्थात उठिए। स्वीकरोतु लीजिए। इदानीं इस समय। भवान आप सब। भवान आप पुल्लिंग। भवन्तः आप सब पुल्लिंग। भवती आप स्त्रीलिंग। भवत्यः आप सब स्त्रीलिंग। शृणोतु सुनिए। करोतु करिए, कीजिए। उपविशन्तु बैठ जाएं, बैठ जाइए। सह वह पुल्लिंग, सा वह स्त्रीलिंग। एषः यह पुल्लिंग। इस प्रकार इस पाठ के कुछ शब्दार्थ थे। इसे
स्मरण रखना आवश्यक है। अब प्रस्तुत पाठ के वाक्यार्थ को हम सभी जानेंगे। शिक्षकः शिक्षक, भो रमेश, अय रमेश, भवान उत्तिष्ठतु, आप उठिए, पुस्तकं स्वीकरोतु, पुस्तक लीजिए, इदानीं पठतु, इस समय पढ़िए, रमेशः रमेश, किं पठामि श्रीमन्, क्या पढ़ूं श्रीमन्, कृष्ण, भवान कथां लिखतु, कृष्ण, आप कहानी लिखिए, विवेक, भवान कथां शृणोतु, विवेक, आप कहानी सुनिए, भवन्तः उत्तिष्ठन्तु, आप सभी उठिए, भवन्तः कथां पठन्तु, आप सभी कहानी पढ़िए, भवन्तः कथां लिखन्तु, आप सभी कहानी लिखिए, भवन्तः कथां शृण्वन्तु, आप सभी कहानी सुनिए। शिक्षकः शिक्षक, भो राधे, अय राधे, भवती अत्र आगच्छतु, आप यहाँ आइए, सुधाखंडं स्वीकरोतु, चौक लीजिए, इदानीं लिखतु, इस समय लिखिए, राधा राधा, अहम किं लिखामि मान्य, मैं क्या लिखूं मान्य, शिक्षकः शिक्षक, गीतं लिखतु, गीत लिखिए, शुभे भवती गीतं पठतु, शुभे आप गीत पढ़िए, नलिनी भवती गीतं गायतु, नलिनी आप गीत गाइए, शालिनी भवती गीतं शृणोतु, शालिनी आप गीत सुनिए, भवत्यः आगच्छन्तु, आप सभी आइए, भवत्यः गीतं लिखन्तु, आप सभी गीत लिखिए, भवत्यः गीतं पठन्तु, आप सभी गीत पढ़िए, भवत्यः गीतं गायन्तु, आप सभी गीत गाइए, भवत्यः गीतं शृण्वन्तु, आप सभी गीत सुनिए। इस प्रकार इस पाठ का वाक्यार्थ संपन्न हुआ। अब इस पाठ के अंत में कुछ अभ्यास कार्य दिए गए हैं, उसके बारे में जानेंगे। अभ्यासः, प्रथमं प्रश्नः एकवचनं बहुवचनं क्रियारूपं लिखतु च स्मर्तु। गायतु गायन्तु, खादतु खादन्तु, पठतु पठन्तु, लिखतु लिखन्तु, वदतु वदन्तु, हसतु हसन्तु, क्रीडतु क्रीडन्तु, पश्यतु पश्यन्तु, भवतु भवन्तु, जीवतु जीवन्तु, गच्छतु गच्छन्तु,
नृत्यतु नृत्यन्तु एषः एते एषा एताः आगच्छतु आगच्छन्तु उत्तिष्ठतु उत्तिष्ठन्तु करोतु कुर्वन्तु शृणोतु शृण्वन्तु उपविशतु उपविशन्तु धावतु धावन्तु पिबतु पिबन्तु तरतु तरन्तु प्रक्षालयतु प्रक्षालयन्तु परिवेशयतु परिवेशयन्तु सः ते सा ताः द्वितीयः प्रश्नः एतेषां वाक्यानां बहुवचनवाक्यानि लिखतु। इन वाक्यों का बहुवचन वाक्य लिखिए। यथा भवान पाठं पठतु, भवन्तः पाठं पठन्तु। क भवती कथां लिखतु, भवत्यः कथां लिखन्तु। ख सः गीतं शृणोतु, ते गीतं शृण्वन्तु। ग सा गीतं गायतु, ताः गीतं गायन्तु। घ एषः कार्यं करोतु, एते कार्यं कुर्वन्तु। तृतीयः प्रश्नः एतेषां वाक्यानां एकवचनरूपं लिखतु। यथा भवन्तः श्लोकं वदन्तु, भवान् श्लोकं वदतु। क भवत्यः पुस्तकं पश्यन्तु, भवती पुस्तकं पश्यतु। ख भवन्तः सुखेन जीवन्तु, भवान् सुखेन जीवतु। ग भवन्तः गीतं गायन्तु, भवान् गीतं गायतु। घ भवन्तः अध्ययनं कुर्वन्तु, भवान् अध्ययनं करोतु। अंग भवत्यः उपविशन्तु, भवती उपविशतु। इस प्रकार इस पाठ की प्रस्तुति संपन्न होती है। नमो नमः। पुनर्मिलामः। धन्यवाद।